अतो यद्ब्रह्मविलवम् अतो यद्ब्रह्मविलवम् अतो यद्ब्रह्मविलवम् अतो यद्ब्रह्मविलवम् अतो यद्ब्रह्मविलवम् पुतॄणाञ्च यमस्य च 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 वरुणस्याश्विनोरग्निः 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 मरुताञ्च विहायसाम् मरुताञ्च विहायसाम् मरुताञ्च विहायसाम् मरुताञ्च विहायसाम् मरुताञ्च विहायसाम् कामप्रजवणम् मे अस्तु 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 सह्येवास्मि सनातनः सह्येवास्मि सनातनः सह्येवास्मि सनातनः सह्येवास्मि सनातनः सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो राजोधनम् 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 पुत्रानापो देवी रिहाहिता पुत्रानापो देवी रिहाहिता पुत्रानापो देवी रिहाहिता पुत्रानापो देवी रिहाहिता पुत्रानापो देवी रिहाहिता